महेश विलेशय भूषण भो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् उभयादिव्य सुमङ्गल विग्रहया लिङ्गित वामाङ्ग विभो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् दूरीकुरु मामज्ञमनाथं दूरीकुरु मे दुरितं भो साम्ब सदाशिव शम्भो शङ्कर शरणं मे तव चरणयुगम् शिवाय नमः शिवाय नमः शिवाय नमः नमः शिवाय शिवाय नमः शिवाय नमः शिवाय नमः नमः शिवाय समेत पश्यतामि सौभाग्यमस्य दत्वायास्तं विपरे नमः
లైట్ కూడా పైన పెట్టుకుందాం. మయి దేవాద్రవిణమాయనందాం మయ్యాశీనస్తు మయి దేవహూతే దైవ్యాహోతా రామణచంద్రపూర్వేరిష్టాస్యామ ధర్వాసువీరాః లక్ష్మీకేనందమయోధిరోదామే దేవేశ్వరవే రుణః ప్రణోద విశ్వే దేవాసయ వీరయుద్ధం ఆస్మై ప్రజయామాత్రణభిర్మారధామతిహృదేశోపరాజం అగ్నిర్విశాచిత్రప్రబోధాగ్నేశత ధాతాధాతృణాం భువనాత్ బృహస్పతి ప్రసోదాస్తానం చంద్రపుంహసః ఫలం మనోరథ ఫలం పుత్రపౌత్ర ప్రవర్ధనం యస్మాత్ తస్మాత్ శివం మే శాంతిం ప్రయచ్చ మే. యత్ర యోగేశ్వర కృష్ణ యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్గుదేవో విద్యమానే ధర్మధర్మమాన దేవతాభ్యో నమః కర్మాభ్యో నమః. ఓం ఆత్మదేవో భవ పితృదేవో భవ ఆచార్యదేవో భవ అతిథిదేవో భవ బ్రహ్మభూర్భువస్సు పరోం మమ అనుకోండి. ప్రథమ పాదే జంబూద్వీపే భారతవర్షే మేరో దక్షిణవిభాగే శ్రీశైలస్య వాయవ్య ప్రదేశే కృష్ణా గోదావర్యోర్ మధ్యదేశే విశిష్టాయాం శుభతిథౌ శ్రీపరమేశ్వరముద్దిశ్య శ్రీపరమేశ్వర ప్రీత్యర్థం पस्पुलेट गोत्रोद्भवस्य संतोष कुमार नामधेयस्य धर्मपत्नी समेतायाः स्वर्णलता नामदेवत्याः साहिती नामदेवत्याः सिद्धेश नामधेयस्य सभ्रातृकस्य लक्ष्मण नामधेयस्य धर्मपत्नी समेतस्य अर्चना नामदेवत्याः सपुत्रिकायाः यशश्री नामदेवत्याः नित्या नामदेवत्याः शिवराज नामधेयस्य सह कुटुम्बानां कीया नामधेयस्य गिरिपालगोत्रोद्भवस्य सुचरिता नामदेवत्याः आश्रिता नामदेवत्याः सिद्धार्थ नामधेयस्य सह कुटुम्बानां शोणकर्षगोत्रोद्भवस्य लक्ष्मीनारायण शिवप्रसाद नामधेयस्य धर्मपत्नी समेतस्य कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुष अर्थता सिद्ध्यर्थं मम गृहे विद्या धन कनक वस्तु व्यापार उद्योग अभिवृद्ध्यर्थं शत्रु पराजय सिद्ध्यर्थं शिवलीला कल्याण महोत्सव आख्यं कर्म करिष्ये. करिष्ये कलशगन्धपुष्पाक्षतैरभ्यक्ष्य हस्तेनाच्छाद्य ओम कलशस्य मुखे विष्णुः नमो मृतभावस्सम्राडावो विराडावस्वराडावच्छन्दानुष्यावो ज्योतिगुष्यावो यजो नर्मदे सिन्धुकावेर्योगेऽस्मिन् सन्धिं कुरु
तुङ्गभद्रा च पुष्पवेणी च गौतमी भागीरथी च विख्याताः पञ्चगङ्गा प्रकीर्तिताः आयान्तो श्रीमहागणाधिपतिदेवता पूजार्थं दुरितक्षयकारकाः आपो वा इदं सर्वं विश्वभूतान्यावः प्राणा वा आपदाः आयान्तु देवशोधार्थं दुरितक्षयकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य పూజా ద్రవ్యాల మీద దేవుడి మీద మీ మీద చదువుకోండి कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य पवित्रो सर्वावस्थां गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सभाख्याभ्यन्तरश्रुतिः पुण्डरीकाक्ष पुण्डरीकाक्षाय కోటి సూర్య సమప్రభ నిర్విఘ్నం గురుమే దేవ సర్వకార్యేషు సర్వదా శ్రీమన్మహాగణాధిపతయే నమః ఓం అసునీతే పునరస్మాతు प्राणमहनोधे भोगमानामृतमापः प्राणानेव यथा स्थानं पक्वयते अथ ध्यानम् ఓం గణానాః गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदाय शृण्वन्नोतिभिस्सेदसादनम् మహాగణాధిపతయే నమః ధ్యాయామి ध्यानं समर्पयामि महागणाधिपतये नमः आवाहयामि आसनं समर्पयामि महागणाधिपतये नमः हरितस्वर्ण हेम सिंहासनार्थम् अक्षतान् समर्पयामि महागणाधिपतये नमः पादयोः पाद्यं समर्पयामि महागणाधिपतये नमः हस्तयोः अर्घ्यं समर्पयामि महागणाधिपतये नमः शुद्ध आचमनीयं समर्पयामि महेरणाय चक्षुषे स्वतमोरदस्तस्य भाजे देहनः शरीरेण मातरः रङ्गमामवो यस्य क्षयागतिं तथा महावस्त्रार्थम् अक्षतान् समर्पयामि परमं पवित्रं प्रजापते सागं पुरस्तात् आयुष्यपत्र्यं प्रतिमञ्जुषभ्रयज्ञापवेदं परमस्तु तेजः वेदार्थम् अक्षतान् समर्पयामि ईश्वरेवं सर्वभूतानां हरिद्रां मातृकीर्पये कैलासवासिने देवी कस्तूरी तिलकाधरी नमः नमः कर्णिकाय नमः लंबोदराय नमः नारायणाय नमः ओम विघ्नराजाय नमः नारायणाय नमः ओम धूमकेतवे नमः अध्यक्षाय नमः बालचंद्राय नमः नारायणाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः पूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः कुमारपरमे नमः श्रीमहागणाधिपतये नमः नानाविध परिमल पत्र पुष्प अक्षतान् समर्पयामि धूपमाघ्रापयामि आघ्रापयामि प्रत्यक्षाखण्डदेवं सन्दर्शयामि दीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं तथा नैवेद्यम् ओम भूर्भुवस्वः प्रोक्ष्यापरिषज्यानन्दमासत्यान परिषज्यामे अमृतमस्त्वामृतमस्तर्मसे श्रीमन्महागणाधिपतये नमः अवसरार्थं फलं निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे नमः भगवानेयं समर्पयामि प्रदापिधानमसे उत्तराभोजनं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्ध आचमनीयं समर्पयामि ताम्बूलं भोगे फलैश्च कर्पूरैर्नागमल्लीदलैर्युतं तायोगसमायुक्तं ताम्बूलं प्रतिगृह्यताम् गणाधिपतये नमः ताम्बूलं समर्पयामि ताम्बूलदर्शनानन्तरं आचमनीयं समर्पयामि ताम्बूलं समर्पयामि ताम्बूलचर्वणानन्तरं मुखे शुद्ध आचमनीयं समर्पयामि अथ आनन्दमङ्गलकर्पूरयज्ञ नीराजनं दर्शयामि
ईराजनानन्तरं मुखे दग्ध आचमनीयं समर्पयामि नमस्करोमि रक्षां धारयामि जय बोलो गणेश भगवान की అందరూ పుష్పాలు అక్షతలు చేతిలోకి తీసుకోండి ఓం సమఖష్టేకదంతశ్చ కపిలాగజకర్ణికః కేతుర్గణాక్షః శైతాని నామాని యః పఠే క్షణయాదపి రామే సర్వకార్యేషు విఘ్నస్తస్య న జాయతే దంతిః ప్రచోదయాత్ శ్రీ మహాగణాధిపతయే నమః నమః ప్రమథపతయే నమస్తే अस्तु लंबोदराय एकदंताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः महागणाधिपतये नमः मंत्रपुष्पाञ्जलिं समर्पयामि वेदोक्तसवर्णितये मन्त्रपुष्पं समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि पुनः पूजाञ्जलिष्ये आच्छादयामि नामाभ्यां वेदयामि प्रत्यन्दर्शयामि नमस्कारयामि वाक्यं घोषयामि आस्तोलिकानारोहयामि अश्वानारोहयामि आरोहयामि पूजकारोहयामि स्तराजोपचारदेवोपचारशक्तिपचारमन्त्रपचारपूजाः समर्पयामि यस्य स्मृत्यादनामोऽज्ञानः पूजा क्रियादिशो सम्पूर्णसद्यावन्दे समच्युतम् मन्त्रहीनं क्रियाहीनं मंत्रहीनं क्रियाहीनं भक्तिहीनं गणेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तुते प्रार्थनं అందరూ పుష్పాలు చేతులు తీసుకొని ఓం గం గణపతయ నమః అన్న స్వామి నామాన్ని స్మరిస్తూ స్వామివారిని ధ్యానిస్తూ ఉండండి यस्य स्मृत्यादनामोऽज्ञानः पूजा क्रियादिशो योनं सम्पूर्णतां याति सत्यवन्दे गणाधिपम् महागणाधिपति प्रसाद फल सिद्धिरस्तु तथास्तु धर्माणि पठवान्यासन्न देहागं महिमानस्सदन्ते नेत्रपूर्वे साध्याः सन्ति अस्माकं देवो धर्मादेवो धराः प्रेरेतस्येत्थर्गस्तत्वरेण्यमुपास्महे मम शरीर
पांचभौतिक सिद्ध्यर्थम श्री शिवपंचायतन समेत सिद्धेश्वर स्वामी देवता परिपूर्ण अनुग्रह प्राप्त्यर्थम श्री शिवपंचायतन समेत सिद्धेश्वर कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम नमस्ते रुद्रमण्डव उदोदेश्वरे नमः। नमस्ते अस्तु धन्मने बाहुभ्यां कृते नमः। जातः शिवतमा शिवं बभूवते धनुः शिवाशरभ्या जातवदया नो रुद्रमृया। ओम नमो भगवते रुद्राय नमो पूर्वाङ्गं रुद्राय नमः। महापापनाशनं महापापहरं वन्दे मकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम निधनपदये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वराय नमः। ज्वरलिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गद्वस्थापयति पाणिमन्त्रं पवित्रम्। ओम नमो भगवते रुद्राय नमो दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं वरं वन्दे शिकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम शिं अवैतमृत्युरमृतन्नागन्वैव स्वतो कृणोतु पर्णं वनस्पतेरिवाभिनः श्वेतां वै सततां नश्यतीपतिः। ओम नमो भगवते रुद्राय शिं ओम पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणम् वामे शक्तिधरं वन्दे मकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम वां प्राणानान्तर्जलसुरुद्रोमाविशान्तकः तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ओम नमो भगवते रुद्राय वां ओम उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरम् यल्लिङ्गं पूजये नित्यं जकाराय नमो नमः। ओम भूर्भुवस्सुवः ओम यं यो रुद्रो अग्नो यो अप्सुयो जतेषु यो रुद्रो विश्वाभुवना विवेद तस्मै रुद्राय नमोऽस्तु। ओम नमो भगवते रुद्राय यं ओम ऊर्ध्वाङ्गरुद्राय नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि ब्रह्मणाञ्जनतिर्गं व्यावृत्तपिण्डेक्षणं कर्णोद्भासितभोगमस्तमृतोद्गीर्णदं श्लाघुरम् सर्वत्रोदकपालशक्तिशकलव्यागीर्णसत्सेकरम् वन्दे दक्षिणमेश्वरस्वरूपम्। ओम नमो भगवते रुद्राय नमो दक्षिणमुखाय नमः। ओम शिं सद्यो जातं प्रपद्यामि सद्यो जाताय मे नमो नमः। भवे भवे नाति भवे भवस्वना भवोद्धवाय नमः। कालेयाचलमिन्दुकुन्दधवनं मोक्षीयभवेन परम् भस्माभ्यक्तमनङ्गदेहलाज्वालवीयोधनम् ब्रह्मेन्द्रादिवरुद्गणेश्वरेभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं सामोघं पश्चिमम्। ओम नमो भगवते रुद्राय शिं ओम पश्चिममुखाय नमः। ओम वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबलाय नमः सर्वभूतगमनाय नमो हनुमन्मनाय नमः। गौरं कुङ्कुममङ्गलं सुजगं व्यापाण्डगण्डस्वरम् गुरुविक्षेपकटाक्षवीक्षणम् स्निग्धं बिम्बफलाधरं प्रहसनम् अधराय महेश्वरः। एताभ्यो दशदिभ्यस्तु सर्वतः पातु शङ्करः। नारुद्रो रुद्रवत्सगेत व्यासपूर्वकञ्चमहोमार्गाभिषेकप्रतिन्याख्यास्यामः। याते रुद्रशिवा तनोरघोरा पापकाशिनी तयास्तमभाषन्तमयागिरिसन्ताभिजागतीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि तेषाकुं सहस्रयोजने पतङ्गानि दम्पति शिरसे नमः। सहस्राणि सहस्रयोजे रुद्रादिभूम्याम् तेषाकुं सहस्रयोजने पतङ्गानि दम्पति ललाटाय नमः। हंसस्य विषद्वसुरन्तरिक्षसद्भोता वेदशतदिषद्वरोणसद विषद्वसदृतसद्व्योपसद्या गोचारदुजाद्रिजासं बृहत् गुरोर्मध्याय नमः। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
नेत्राभ्यां नमः नमः श्रुत्याय जपत्याय नमः कार्त्याय नीत्याय नमः सूर्याय सरस्याय नमः नाद्याय वैशन्द्राय करणाभ्यां नमः मानस्तोर्येतनयेमानाविषमानोगोषमानोस्वेषुलीकृशः वीरान्नानोरुद्रभामितोपधीराविष्णुत्वमनसाभिधेमते नासिकायै नमः अमदत्यधमस्पगुं सहस्राक्षशेषुधे निषेधशिष्याणामुखाशुभोस्सुमना भव मुखाय नमः नीलग्रीवाशिखण्ठानां गात्रयोजने सन्मानमसि उपकण्ठाय नमः नमस्ते अस्त्वादुधाजानातदाय धृष्णवे उभाभ्यां तदे नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते सर्वेणहस्ते बभूवते धनुः तया अस्मान् विश्वदस्मवेक्षणया परिभृता उपबाहुभ्यां नमः ये दीर्घाय प्रचलितसुखावन्तोऽनुसंज्ञः तेषां सहस्रयोजने वदन्वानन्दसि अस्ताभ्यां नमः सद्योजाताय वै नमो नमः भवे भवे नाति भवे भवस्वमान् भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविगणाय नमो बलविगणाय नमो बलाय नमो बलप्रबोधनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः तर्जयेभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तुतः शिवो कनिष्ठिकाभ्यां नमः नमो भक्तिर्गेभ्यो देवानागुंहृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः रक्षाभ्यां नमः नमो हिरण्यवाहवे श्रेयान्ये दिशान्ये नमः पार्श्वाभ्यां नमः विद्यद्धवक्तवर्तिनो विशल्यो बाणवागुमुदा अरेशन्नस्येतमाभरस्य शङ्कथे जठराय नमः हिरण्यगर्भस्वमर्ददाग्रे भूतस्य दातपदरेव आसीत् सदाधारं पृथिवीत्यामुदेवान् तस्मै देवाय हविषा विधेम नामदेव तन्वानि सन्तति मुख्याय नमः येषां सहस्रयोजने तन्वानि सन्तति अण्डाभ्यां नमः अक्षरं परमं पदं वेदानागुं सर्वोत्तमं जातवेदशेषरस्य माता ब्रह्मभूर्भुवस्सुवरम् अपाराय नमः उपस्पृश्य मानवमहान्तमुदमानोर्भगं मानोक्षन्तमुदमानोक्षरं मानवधे पितरमोदमातरं प्रियामानस्तर्वोरुद्रवीरितः ऊरुभ्यां नमः एतद्रुद्रभागस्तन्दुषस्तुतेनावसेन परोमोजवतो केश्यवदधन्नवाकनाकास्तकृतिवासाः जाभ्यां नमः बृहस्पते परियार्थेन क्षोहा विग्रामं अपवादमानः जङ्घाईशः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मूर्धने नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसन्यासे योगः हंसानुष्ठाभ्यां नमः हंसेतर्जनेभ्यां नमः हंसों मध्यमाभ्यां नमः हंसै अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकनिष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं सरसे स्वाहा हंसों शिखायै वषट् हंसैं कवचाय हुन् हंसौं नेत्रद्वयाय वषट् हंसः अस्त्राय भण् भूर्भुवस्वरोमितिबन्धः ध्यानम् ब्रह्मावस्थं गगनादिशोऽन्यं चिद्रोपदीपं दिविरापहारम् पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपम् देहो देवालयः प्रोक्तो जीवो देवः सनातनः त्यजेदग्नानिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंस हंसेति यो ब्रूयात् हंसो नाम सदाशिवः एवं ध्यासविधिकृत्वादुःसम्पुटमारभेत् इन्द्रादीन् दिक्षुविन्दस्य ॐ भूर्भुवस्सुवः ॐ नमः शब्दमेतमयोरुद्राय ॐ नमोस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं अमस्करसुरवस्वाप्रोत्रेणानीकेन बाहिमाग्नेर्गृहीणामाहिंसीः ॐ नमो भगवते रुद्राय
मामाहिंसीः ॐ नमो भगवते रुद्राय ॐ कण्ठस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ लुं सम्राटस्य कुशानो रौद्रेणानेकेन माहिमाग्नेर्गृहे मामाहिंसीः ॐ नमो भगवते रुद्राय ॐ बाहुस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ लुं प्रक्षज्योतपमानो रौद्रेणानेकेन माहिमाग्नेर्गृहे मामाहिंसीः ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं रौद्रेणानेकेन माहिमाग्नेर्गृहे मामाहिंसीः ॐ नमो भगवते रुद्राय ॐ नाभिस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं रौद्रेणानेकेन माहिमाग्नेर्गृहे मामाहिंसीः ॐ नमो भगवते रुद्राय ऐं ॐ कटिस्थाने श्रीरुद्राय नमः ॐ भूर्भुवस्सुवः रौद्रेणानेकेन माहिमाग्नेर्गृहे मामाहिंसीः ॐ नमो भगवते रुद्राय भूत प्रेत पिशाच बद्ध ब्रह्मराक्षस यक्ष यमदूत शाकिनी ढाकिनी हाकिनी शत्रु सर्पः आपद तस्कर ज्वर उपद्रवज उपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु मम सह कुटुम्बं रक्षन्तु यजमानकं रक्षन्तु ॐ राज्योतिर्जुषतामाख्यं विच्छन्न यज्ञकं सर्वं दधातो विश्वे देवाय नमः गुह्याय नमः अवोध्यज्ञः समिधाजनाना प्रतिधेन विभाजते उषासो यः प्रभया मुज्जिहादा प्रभानवस्य सर्वेनागमच्च आभ्यै नमः पृथिव्यायम् अभागुं वेदागुं सजन्मदे प्रदयाय नमः ऊर्ध्वानं देवार्जं पृथिव्या वैश्वानरभृताय दातमग्निम् कवेमसम्राजमदभिञ्जनानामासन्नावात्रं जनयन्त देवाः कण्ठाय नमः देवर्मभिश्चादयामि सोमस्ताराजामृतेनाभिवस्ताम् पुरोर्वरीयो परिवस्ते स्तुतिर्दन्तामनुवदन्तु देवाः मुखाय नमः वेदाय दिवापापवोऽसि वैश्वानरो यदिवा वै दिलोऽसि शं प्रजाभ्यो ददमानाय लोकम् ऊर्जं पुष्टिन्ददभ्यापवत्सा शिरसे नमः अस्मै दशमकं होतः प्रत्यशृणोत् सदशहोतोपवद दशहोतोहाताय वै नमो नमः भवे भवेनातिभवे भवस्ममान् भवोद्भवाय नमः रामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रप्रथाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरघोरतरेभ्यः पुरसा श्री भवानी शंकर स्वामी देवताभ्यो नमः पुरसा नमामि ओम देवाय हविषाभिधेमा शिरसा नमः शिरसा श्रीश्वर स्वामी देवताभ्यो नमः शिरसा नमामि सिद्धेश्वर स्वामी देवताभ्यो नमः शिरसा नमामि ओम महेद्यौ मनसा नमः मल्लिकार्जुन स्वामी देवताभ्यो नमः मनसा नमामि पुष्पासे पृथिवे पदभ्यां पुरत्राते मनतां विष्ठितं जगतां सदन्तभेदजोरित्रेण देवैर्दूरात् गरीयोपसेत शत्रून् महाकालेश्वर स्वामी देवताभ्यो नमः वदसा नमामि भूयिष्ठान् देवमुक्तिं विधेमा नमः काशेश्वर स्वामी देवताभ्यो नमः नमामि तराभ्यां नमः अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः नमामि संविधानः कर्णाभ्यां कृष्णेश्वर
मनसा वचसा तथा पद्भ्यां कराभ्यां कर्मणाभ्यां प्राणायामं अष्टांगोच्यते। नमो
भूप्याय च नमो कृष्णाय च कृष्णाय च नमो मेघ्याय च मध्यज्ञाय च नमः इंद्रियाय च तप्याय च नमो भाग्याय च श्रियाय च नमो भास्कराय च वासुदेवाय च सोमाय च भद्राय च नमस्ताम्राय च मणाय च नमः शंकराय च विष्णुपतये च नमः राज च भीमाय च नमः अग्ने वधाय च दूरे वधाय च नमः अन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिभेषेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शंकराय च भयस्कराय च नमः शिवाय च जगदराय च नमः वीर्याय च पूज्याय च नमः भार्याय च भार्याय च प्रकरणाय च ओद्धरणाय च नमः आभार्याय च आभार्याय च नमः शिष्याय च भेन्द्याय च नमः सत्याय च प्रभात्याय च नमः इंद्राय च प्रवत्याय च नमः निवसनाय च शिवाय च नमः कलमने च वरदाय च नमः भोगाय च भक्ताय च नमः स्तव्याय च भेन्द्याय च नमः भाग्याय च वनेष्ठाय च नमः दत्ताय च वेष्ट्याय च नमः कामं सव्याय च रजस्याय च नमः शुष्ट्याय च हर्याय च नमः लोभ्याय च लभ्याय च नमः ऊर्जाय च सूर्याय च नमः पर्याय च वर्णश्याय च नमः प्रमाणाय च भिक्खवे च नमः आभ्यदते च प्रभ्यदते च नमः रक्षणेभ्यो देवानात्मकृतेभ्यो नमः क्षीणकेभ्यो नमः विष्णुकेभ्यो नमः आनिर्हतेभ्यो नमः आमेवस्तेभ्यः रामेन्द्रस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मालोभो येषां किञ्चनामवतो राधेर्विष्णुशिवाजो शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति जयामामृतदीपसे मातुमृताय नमसे महन्दिने श्रियद्वीराय प्रभरामहे मदो विधानशब्दद्विपदे चतुष्पदे विश्वं पुष्टङ्गामे अस्मिन्नाथम् प्रधानावयस्प्रतिक्षयद्वीराय नमसा विधेमते ज्ञानस्तमे सुस्तमे चित्तञ्च महादेवन्तमे चक्षुस्तमे Amen.
रक्षां धारयामि साम्ब सदा शिव नमः शिवाय नमः शिवाय नमः शिवाय नमो नमः उगणाभ्यस्तवं फलेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो अहभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमस्ते संग्रहेन्द्रभ्यश्च वो नमो नमस्त्रभ्यो रथकारेभ्यश्च वो नमो नमः कर्तारेभ्यश्च वो नमो शादेभ्यश्च वो नमो नमः वो नमो नमो विभयभ्यश्च वो नमो नमः श्रभ्यश्च वो नमः आचमनेयं समर्पयामि नमस्करोमि रक्षां धारयामि हर हर नमः पार्वती पतये हर हर महादेव शंभो शंकर एते स्थाने पदरन्तु सदावन्तु यदेतावन्तस्तभूयागुन्दश्चदशार्द्रावतस्थले तेषागुन्दसहस्रयोजने पथन्वानदम्बसे नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे अन्वन्वातो वर्षमिषमस्ते नमस्ते श्रियम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो तस्मै रुद्राय नमोऽस्तु ये ते सहस्रमयुरस्मासामध्योमध्याय हन्तवे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थस्तमे विष्णुस्तमे इन्द्रस्तमे
प्राणश्चवाश्वनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मध्येश्च मे वैश्वदेवश्च मे ध्रुवश्च मे ऋतुग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्यश्च मे वैश्वदेवश्च मे तदीयाश्च मे माहेन्द्रश्च मादित्यश्च मे माक्ष मे तर्योगी च मे पष्ठवाक्ष मे पष्ठौहे च उत्सा च मे वसा च मरसभश्च मे वेहश्च मे नट्वाङ्ग मे धेनश्च महायुर्यज्ञेन कल्पता प्राणो यज्ञेन कल्पता अपारो यज्ञेन कल्पता ज्ञानो यज्ञेन कल्पता चक्षुर्यज्ञेन कल्पता बुद्धोत्रम् यज्ञेन कल्पता मनो यज्ञेन कल्पता वाक् यज्ञेन कल्पता आत्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पता ॐ एकादश मे द्विदश मे पञ्चदश मे सप्तदश मे नवदश मे एकादश मे त्रयोदश मे पञ्चदश मे सप्तदश मे नवदश एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चदशाष्टमे पञ्चदशे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्रपाद नभोमिं विश्वदा वृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदवं सर्वो यद्भोगं यच्छभक्यमायागुष्ठभोरुषः कामोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैत्पुरुषः कालोऽस्येह भवात् पुनः ततो विश्वव्यक्तवतो तस्मात् विराजजायत विराजो अधिपूर्णः सभागो अध्यज्यत पश्चाद्भो विमतो पुनः यत्पुरुषेण हर्षा देवायज्ञपदन्पुरः वसन्तो अस्यासीदास्यो रेष्म यथाश्रद्धरिः सारासारसम्परिधः कृतप्रभगः देवायज्ञज्ञन्तन्वानाः अमद्धं पुरुषं पशोश्च विश्वकर्मणः समवर्तताधि तस्य कष्टाभिधरूपमेति तत्पुरुषस्य विश्वनाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तदेवं विद्वानमद इह भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्वः अजायमानो बहुधा जायते तस्य धीराः परिधान् अयोनिमो परीक्षीणां पदमिच्छन्ति वेधसः यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मणेन्द्रः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः नमसे विष्णुः सूर्यं ब्रह्माण्डं देवस्य कादमिदः प्रथमेश्वरात् राहुभ्यामेण छन्दसा रुद्रास्ता दक्षिणतोऽभिषिञ्चन्तु त्वैश्वरेण छन्दसा आदित्यास्तावश्चादभिषिञ्चन्तु जायतेन छन्दसा विश्वे त्वा देवा उत्तरतोऽभिषिञ्चन्त्वानुष्टुभेन छन्दसा बृहस्पतिस्त्वोपरिष्टादभिषिञ्चतु वाङ्केन छन्दसा इमा रुद्रायस्तिरधन्वने ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय समर्पयामि नमस्करोमि रक्षां धारयामि हर हर नमः पार्वती पतये हर हर महादेव शंभो शंकर ओम नमः शिवाय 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 ఆకలిస్తే మాకు అన్నపూర్ణయ్య దాహమేస్తే నీవు గంగాధరయ్య
శివయ్య పాపములు బాపేటి పరమేశ్వరయ్య భిక్షమిస్తే నీవు ఓ జంగమయ్య మోక్షమిస్తావు కదా మా సంగమయ్య అయ్యా శివయ్య ఆదుకోవయ్య काशिकापुरादिनाथकालभैरवं भजे भानुकोटिभास्वरं दवापि तारकं परं नीलकण्ठमीप्सितातदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथकालभैरवं भजे स्थूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामय भीमविक्रमप्रभो विचित्रताण्डवप्रियं काशिकापुरादिनाथकालभैरवं भजे मुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलस्थितं समस्तलोकनिग्रहं निम्नकण्ठलोचहीमकिङ्कनीलतस्कटिं काशिकापुरादिनाथकालभैरवं भजे धर्मसेतुपालकं स्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णकेशपाशशोभिताङ्गमण्डलं काशिकापुरादिनाथकालभैरवं भजे रत्नपादुका प्रभाविरामपादयुग्मकं निष्ठमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं कलाङ्गदष्टभीषणं काशिकापुरादिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रनाशनम् अष्टसिद्धिदायकं कपालिमालिकाधरं काशिकापुरादिनाथकालभैरवं भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं काशिकापुरादिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोककोपतापनाशनं ते प्रयान्ति कालभैरवाग्रिसन्निधं ध्रुवम् ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनां वृक्षो मुच्यमामृतात् ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय चन्द्रशेखरे रति प्रतिक्षणं मम संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः अघोषजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः हरये नमः श्रीकृष्णयोर्मध्यदेशे सिद्धेश्वर स्वामी देवालय सन्निधौ अस्मिन् वर्तमानव्याहारिकतान्द्रमानेन प्रभवादिषष्टि संवत्सराणां मध्ये स्वस्ति श्री विश्वावसुनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे चतुर्दश्यां वासरः इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमध्यस्या श्रीपरमेश्वरप्रीत्यर्थौ पूर्वसङ्कल्पानुसारेण
स्थैर्य स्थैर्य धैर्य धैर्य वीर्य वीर्य विजय विजय अभय अभय आयुः आयुः आरोग्य आरोग्य ऐश्वर्य ऐश्वर्य अभिवृद्धि अभिवृद्धि सिद्ध्यर्थम धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम मनोभीष्ट मनस्संकल्प सिद्ध्यर्थम मम गृहे धन कनक वस्तुवाहन धेनुकांचन पुत्र पौत्र अभिवृद्धि सिद्ध्यर्थम संकल्पित शिवरात्रि महापर्वणि पुण्यकाल समये पार्वती सिद्धेश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम दिव्य लीला कल्याण महोत्सव आख्यम कर्मणिं करिष्ये చేతిలో నీళ్లు వేసుకొని అక్షతల నీళ్లు ఆ ప్లేట్లో విడిచిపెట్టేసి తదంగ కలశారాధనం కరిష్యే మీ ముందు కలశం ఉంది కదండి దానికి గంధము కుంకుమ అలంకరణ వేసి అక్షతలు వేసుకొని ఆనంద సంప్రోక్ష్య గణపతి ప్రార్థనం కుర్యాత్ సమర్పయామి रक्षणार्थं रक्षाबंधन पूजां आकाशतत्त्वात्मने नमः पुष्पं परिकल्पयामि वायुतत्त्वात्मने नमः धूपं परिकल्पयामि रं तेजस्तत्त्वात्मने नमः दीपं परिकल्पयामि त्वम् अमृततत्त्वात्मने नमः अमृतापहारं परिकल्पयामि त्वं सर्वतत्त्वात्मने नमः रक्षामूलाधिष्ठादेवताभ्यो नमः ताम्बूलादि सर्वोपचारान् परिकल्पयामि श्वेत्ताद इति विधिवत् रक्षाबन्धनं कुर्यात् वेलं रवय ओम स्वामवार की अम्मवार रक्षाबंधन అవుతుంది చూసి నమస్కారం ఓం విశ్వేత్తాదే సరే गंधं परिकल्पयामि आकाशतत्त्वात्मिकायै पुष्पं परिकल्पयामि वायुस्तत्त्वात्मिकायै धूपं परिकल्पयामि तेजस्तत्त्वात्मिकायै दीपं परिकल्पयामि अमृततत्त्वात्मिकायै अमृतोपहारनैवेद्यं परिकल्पयामि सर्वतत्त्वात्मिकायै ताम्बूलादि सर्वोपचारान् परिकल्पयामि निर्गुण निरंजन निर्विकल्प त्रयार्षेय प्रवरान्विता परशिवगोत्रोद्भवस्य सदाशिव शर्मणः पौत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निर्गुण निरंजन निर्विकल्प त्रयार्षेय प्रवरान्विता परशिवगोत्रोद्भवस्य सदाशिव शर्मणः काशी विश्वेश्वर शर्मणः पुत्राय
चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निर्गुण निरञ्जन निर्विकल्पत्रयार्षेय प्रवरान्वित परशिवगोत्रोद्भवस्य अखिलाण्डकोटिब्रह्माण्डनायकाय तत्त्वातीताय आदिमध्यान्तरहिताय श्री सिद्धेश्वर शर्मणे वराय స్వామివారి వాళ్ళ తాతగారి పేరు సదాశివ శర్మణః. అలానే सहस्रपादाक्षिशुरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः. शरणं पवित्रं विततं पुराणं येन कूटस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन कूता अधिपात्मानमरातिन्तरेम. सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्. सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च नमः शिवाय च शिवतराय च. प्राणानायम्या धर्मप्रजा संपत्त्यर्थौ स्त्रियमुद्वहे ज्ञाता प्राणानायम्या ఒకసారి అందరూ కూడా ప్రాణాయామం చేసుకోండి. లోక కళ్యాణార్థం సంకల్పిత సిద్ధేశ్వర స్వామి సహిత కళ్యాణ మహోత్సవాంగత్వేన మయా సంకల్పిత కన్యాదానాంగత్వేన చ వరం మధువర్గేణ పూజయిష్యే. राष्ट्रभृतस्याचार्या सन्धिमातद्योषम् आपःपाद्यं परममन्नाद्यं वीर्यं तेनाहं मधुनामधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादोपधव्योऽसानि. द्वितीयं प्राश्य अयं मधुवर्गो मधुवर्गः यन्मधुनामधव्यं परममन्नाद्यं वीर्यं तेनाहं मधुनामधव्येन परमेणान्नाद्येन वीर्येण परमोन्नादोपधव्योऽसानि. तृतीयं प्राश्य विराजो दोहमरीजमपद्याय विराजाशेषं गच्छता अक्षरः प्रजया भूया सम्मापदासे मत्पयः. प्रियमाणस्य महाजौघस्य मध्ये वराह वैष्णवानन्दनागशेषतक्षकाष्टदिग्गजोपरि प्रतिष्ठिते महर्जनस्तपःसत्यमित्यूर्ध्वशल्लोकानामधो भागे चक्रवालशैलमध्यगतमहासुमेरोः सहस्रशिखरानुवर्ते ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पदन्त सार्वभौम सुप्रती सिद्धवती साध्यवती गान्धर्ववत्यलकावत्यादि पुण्यपुरी विराजिते इन्द्राग्निशृङ्गमाल्यवत्यष्किन्धाष्टशृङ्गौष पञ्चमहानगाधिष्ठा राष्ट्रमगधमालवनेपालकेरळ चोळ पाञ्चाल गौल मलयाळ सिंहल द्रविड द्राविड कर्णाट नाटक कर्माट मराठ पानाट पाट पाण्ड्य पुलिन्दान्ध्र होडकशार्न भोज कुम्भग्ने सावधान श्री लक्ष्मी नारायण ध्यान सावधान वैदेहे वदनाभिलाषणयुतमूकामं सकामं कृतं विख्यातं भुवनत्रयं हरधनुर्भग्नीकृतं लीलया विश्वामित्रपराशरादिमुनिभिस्तत्सन्निधानाञ्चितौ सीतानद्यान सावधान कल्याणाद्रिधनुर्महोज्ज्वलभुजो ग्लौडिम्भशुम्भच्छिराः बिभ्रत्सर्वचराचरात्मजगत्सर्वं सहास्यन्दनः क्षोणेभृन्निजमन्दिरो हरिपदि क्षोणेभ्यकन्यावरः कल्याणोत्सवतत्परस्तभवतां कुर्यात् सदा मङ्गलम् सावधान सुमुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मीनारायण ध्यान सावधान कल्याणं कमनीय कोमलकरैरार्द्राक्षतारोपणौ कन्यादान पुरस्सरौ सुरगुरोर्विप्राशिषानुग्रहौ बाह्वोः कङ्कणबन्धनं दशगुणं माङ्गल्यसूत्रान्वितौ सीताराघवयोर्विवाहसमये देयादिनं मङ्गलौ
सावधान मुहूर्ते सावधान शुभलग्ने सावधान श्रीलक्ष्मी नारायण ध्यान सावधान तदेव लग्नं सुदिनं तदेव पृथिवी ध्रुवं विश्वमिदं जगतो ध्रुवाः पर्वता इमे ध्रुवो राजा विशामयौ इहैवैथिमाव्यधिष्ठाः पर्वत इवाभिचाचलिः इन्द्र इवेह ध्रुवस्तिष्ठः इह राष्ट्रमुधारय अभितिष्ठभृतं यदः अधरे सन्तु शत्रवः इन्द्र इव वृत्रः तिष्ठ अपः क्षेत्राणि कल्पयामि गौर्यै नमः पद्मायै नमः शच्यै नमः मेधायै नमः सावित्र्यै नमः विजयायै नमः जयायै नमः देवसेनायै नमः सदायै नमः स्वाहायै नमः मातृभ्यो नमः लोकमातृभ्यो नमः द्रव्ये नमः पुष्ये नमः तृष्ये नमः आत्मनेशान् कङ्कणैर्मार्जयित्वा सुरभिभिरविन्दैः शम्बकैश्चार्जयित्वा झटिति कनकसूत्रैर्जूटमन्वेष्टयामि माङ्गल्यगौरीदेवताभ्यो नमः धूपमाघ्रापयामि प्रत्यक्षदीपनि नारायण नमोऽस्तुते शरणागत दीनार्कपरित्राणपरायणे सर्वस्यार्थे हरे देवी नारायण नमोऽस्तुते शरणागत परित्राणपरायणे सर्वस्यार्थे हरे देवी नारायण नमोऽस्तुते माङ्गल्यगौरीदेवताभ्यो नमः आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि शिव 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 हर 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 शिव చెప్పండి ప్రజామే प्रिय प्रिया एवं भगस्य द्रव्याणि यज्ञस्य काम्यः प्रियः ददामेत्यग्निर्वदति अन्ते सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन् आदित्य सत्यमोमिते आदस्तत् सत्यमाभरन् कामः समृद्ध्यता प्रजापति स्त्रियां यशः मुष्कलादधात्सवम् कामस्य ధనంలో గాని ధాన్యంలో గాని అన్ని కూడా సమృద్ధిగా ఉండాలి. మన ఇంటికి ఒక 10 మంది వస్తే వారికి భోజనం పెట్టి పంపించే వస్తే మనకు ఉండాలని చెప్పి ఆ యొక్క పార్వతీ పరమేశ్వరుడు శ్రియో మే కామః సమృద్ధ్యతాం ప్రజా మే కామః సమృద్ధ్యతాం పశవో మే కామః సమృద్ధ్యతాం
यज्ञो मे कामः समृद्ध्यता श्रेयो मे कामः समृद्ध्यता हरणमः पार्वतीं समर्पयामि। अभी ये कितना वोल्टेज है? आभरणानि समर्पयामि। 200 जा रहा है। अच्छा था टेंशन कलविकरणाय नमः अक्षतान् समर्पयामि। बलविकरणाय नमः पुष्पैः पूजयामि। ओम निधनपतये नमः। ओम निधनपतांतिकाय नमः। अखंड पुष्पाणि स्वामिवार దగ్గర అమ్మవారి దగ్గర పూజ చేస్తూ ఉంటారు। ఓం నిధనపతये నమః। ओम निधनपतांतिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिंगाय नमः। हिरण्याय नमः। हिरण्यलिंगाय नमः। सुवर्णाय नमः। सुवर्णलिंगाय नमः। दिव्याय नमः। दिव्यलिंगाय नमः। शिवाय नमः। शिवलिंगाय नमः। शिवाय नमः। शिवलिंगाय नमः। शिवाय नमः। शिवलिंगाय नमः। लिंगस्थापयति बाणमन्त्रं पवित्रम्। ओम फलाय देवाय नमः। सर्वाय देवाय नमः। पाक्षदान् समर्पयामि। वनस्पतिर्भवेर्दिव्येन नानागन्धैः संयुतः आद्यः सर्वदेवानां धूपोऽयं प्रतिगृह्यतः। आघ्रापयामि। వెలుగుతున్న దీపాన్ని చూసి నమస్కారం చేసుకోండి। భక్త్యా దీపం ప్రయచ్ఛామి దేవాయ పరమాత్మనే ప్రత్యక్ష దీపం దర్శయామి। ధూపదీపానంతరం శుద్ధాచమనం సమర్పయామి। నైవేద్యం स्वाहा। ओम व्यानाय स्वाहा। ओम उदानाय स्वाहा। ओम समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्धाचमनीयं समर्पयामि। ताम्बूलार्थे अक्षतान् समर्पयामि। मङ्गलनीराजनम्। నీకు కొడుతున్నట్టు నువ్వు డాన్స్ చేస్తున్నావు దగ్గర पतिं पापनाशं परेशं गजेन्द्रस्य कृत्तिं वसानं वरेण्यं जटाजूटमध्ये स्फुरगाङ्गवारिं महादेवमेकं स्मरामि स्मरारिं महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभूतङ्गभूषं विरूपाक्षमिन्द्वर्कवह्निनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं गिरीशं गणेशं गले नीलवर्णं गवेन्द्राधिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानी कलत्रं भजे पञ्चवक्त्रं शिवाकान्तशम्भो शशाङ्कार्धमौले महेशानशूलिं जटाजूटधारिन् त्वमेको जगद्व्यापको विश्वरूपः प्रसीद प्रसीद प्रभो पूर्णरूपं परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकारमोकारवेद्यं यतो जायते पाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वं न भूमिर्न चापो न वह्निर्न वायुर्न चाकाशमास्ते न तन्द्रा न निद्रा न चोष्णं न शीतं न देशो न वेशो न यस्यास्ति मूर्तिस्त्रिमूर्तिं तमीडे अजं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमः पारमाद्यन्तहीनं प्रपद्ये परं पावनं वेतहीनं नमस्ते नमस्ते विभो विश्वमूर्ते नमस्ते नमस्ते चिदानन्दमूर्ते नमस्ते नमस्ते तपोयोगगम्य
ओम माधवाय नमः हस्तं प्रक्षाल्य ओम गोविंदाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः मनिरुद्धाय नमः पुरुषोत्तमाय नमः मथोक्षजाय नमः ओम नारसिंहाय नमः मत्स्कदाय नमः ओम जनार्दनाय नमः ओम वेद्राय नमः ओम हरये नमः ओम श्रीकृष्णाय नमः ओम श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतपिशाचाः उत्तिष्ठन्तु भूतपिशाचाः परमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रेत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे कृष्णागोदावरीयोर्मध्यदेशे देवालयसन्निधौ अस्मिन् वर्तमानव्यवहारिकचान्द्रमाणेन प्रभवाराजने शिशिरऋतो माघमासे कृष्णपक्षे चतुर्दश्यां वासरः वासरस्तु भानुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं पूर्वसंकल्प अनुसारेण एवं गुण विशेषेण विशिष्टाया शुभतिथौ परमेश्वरं उद्दिश्य परमेश्वर प्रीत्यर्थं मया संकल्पित कर्मणि ज्योतिर्लिंगार्चन अहं करिष्ये।
सद्योजातं प्रपद्यामि अक्षतलं सर आवाहयामि सद्योजाताय वै नमो नमः आसनार्थम् अक्षतान् समर्पयामि श्रेष्ठाय नमः उपवेदार्थम् अक्षतान् समर्पयामि रुद्राय नमः आभरणार्थम् खट्वांगिरे नमः ओम विष्णुवल्लभाय नमः ओम शुभनिष्ठाय नमः ओम अंबिकानाथाय नमः ओम श्रीकंठाय नमः ओम भक्तवत्सलाय नमः ओम भवाय नमः ओम सर्वाय नमः ओम त्रिलोकेशाय नमः ओम श्रुतिकंठाय नमः ओम शिवाप्रियाय नमः ओम उग्राय नमः ओम कवचने नमः ओम कठोराय नमः ओम त्रिपुरांतकाय नमः ओम वृषांकाय नमः ओम वृषभारूढ़ाय नमः ओम भस्मोद्धूलविग्रहाय नमः ओम सामप्रियाय नमः ओम स्वरमयाय नमः ओम त्रयीमूर्तये नमः ओम अनीश्वराय नमः ओम सर्वज्ञाय नमः ओम परमात्मने नमः ओम सोमसूर्याय नमः ओम पशुपतये नमः ओम देवाय नमः ओम महादेवाय नमः ओम अव्ययाय नमः ओम सहस्राक्षाय नमः ओम सहस्रपदे नमः ओम अपमदेवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमः ओम नमो वृक्षेभ्यो नमः ओम हरिकेशेभ्यो नमः ओम पशूनां पतये नमः ओम नमः सस्पिञ्जराय नमः ओम कृषिमते नमः ओम पथीनां पतये नमः ओम नमः श्रवाय नमः ओम प्रतिश्रवाय नमः ओम नमः आशुषेनाय नमः ओम आशुरथाय नमः ओम नमः शूराय नमः ओम नवभिन्दते नमः ओम नमो वर्मिणे नमः ओम मनोधिने नमः ओम नमो बिल्बिने नमः ओम कवचिने नमः ओम नमः श्रुताय नमः ओम श्रुतसेनाय नमः ओम नमो गन्धभ्याय नमः ओम आहनन्याय धूरसधोर्वधोर्वं गन्धोर्वतयोस्मान्धोर्वगन्धोर्भयं भयं धूर्वावस्त्रम् रामसे धूपं पुष्पमह्यमामहतीवनं च दिशो दिशा साक्षात् दीपन्दरशयामि धूपदीपानन्तरम् धूपदीपानन्तरं पुष्पा आगमनीयं समर्पयामि नैवेद्यम् ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम उदानाय स्वाहा ओम सपानाय स्वाहा ओम ब्रह्मणि समर्पयामि अमृतापिधानमसि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे ओम पार्वती पदे हर
शंकर भगवान के मंत्रपुष्पम धाता पुरस्ताद्यपदादहारा शक्र प्रविद्वान् प्रतिष्ठितस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते राजाधिराजाय प्रसह्य साहिने नमावजुन्मयेश्वराय गुरुमहे समे कामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु वैयज्ञस्त्वं वशक्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः मन्दलाप आपोज्योतेन सोमृतं ब्रह्मभूर्भुवस्सुवरो अथैतं विष्णवे चरन्निरुपपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति स्तोत्र जुहोति विष्णवे नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रमेये अमृतत्वमानसुः परेण नागन्धिः तद्गुहायां विभ्राजते तज्जतयो विशन्ते वेदान्तविज्ञानसनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परावृतात् परिमुच्यन्ते सर्वे दह्रं विपापं परमेष्मभूतं यत्पुण्डरीकं पदमध्यसङ्गस्थम् तत्रापि दह्रं गगनं विशाखस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्मरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्री सांगसपरिवार समेतं श्री सिद्धेश्वर स्वामिने नमः तव पादारविन्दयोः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणम् అందరూ కూడా ప్రదక్షిణాలు చేసుకొని కుడివైపు నుంచి 3 సార్లు తిరగాలి యాని కాని జవాబాని జన్మాని తాని ప్రణశ్యంతి ప్రదక్షిణ పదే పదే పాపోహం పాపకర్మాహం పాపాత్మా పాపసంభవా మాం కృపయా దేవ శరణాగతవత్సల అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్ష మహేశ్వర ఆత్మ ప్రదక్షిణ నమస్కారాన్ సమర్పయామి पुनः पूजां च करिष्ये चक्रमाच्छादयामि सामनाभ्यां वेदयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि वृषभान् आरोहयामि समस्तराजोपचार शक्त्योपचार भक्त्योपचार पूजां समर्पयामि यस्य स्मृत्याचरां पूजा क्रियादिषु योनं संपूर्णदायाति सद्यो वन्दे तमच्युतम् అందరూ కూడా చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వర యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే అనేన యథాశక్తి సద్యోజాత విధానేన షోడశ ఉపచార పూజయ భగవాన్ సర్వాత్మకః సర్వం శ్రీ ఏతత్ఫలం పరమేశ్వరః అర్పణవస్తు అపరాధ సహస్రాణి క్రియంతే అహర్నిశం మయా దాసోయం ఇతి మాం మత్వ క్షమస్వ పరమేశ్వర ఆవాహనం నజానామి విసర్జనం పూజాంచైవ నజానామి క్షమ్యతాం పరమేశ్వర అపరాధపూర్వక నమస్కారాన్ సమర్పయామి. మనం కార్యక్రమం
ఇక్కడ నుంచి ఇప్పటి వరకు కూడా ఎలాంటి లోటుపాట్లు ఏమైనా జరిగినా కూడా భక్తి శ్రద్ధలలో కూడా ఏమైనా లోటుపాట్లు జరిగినా కూడా క్షమించమని స్వామివారిని వేడుకోండి. అలానే లెంపలు వేసుకో. శతమాయుర్మరుత ఏనావర్ధయంతి శతమేన మేమాత్మానం భవతి శతమనంతం భవతి శతమైశ్వర్యం భవతి శతమితి శతం దీర్ఘమాయుః. ఆయుర్దా అగ్నే హవిషాజుషాణా భృత ప్రతేకా భృతయా నిరేధే భృతం పీత్వా మధుచారుగవ్యం పితేవ పుత్రమభిరక్షతాదిమం పశ్యతి పుత్రం పశ్యతి పౌత్రం ప్రజయా పశుభిర్మిథునైర్జాయతే యస్యేవం విదుషోऽగ్నిహోత్రం జుహ్వతి యౌచేన దేవం వేద. దేవాగాతవిదో గాతవిదో దేవా దేవాగాతవిదో గాతుం గాతుం గాతవిదో దేవా దేవాగాతవిదో గాతుం గాతవిదో గాతుం గాతుం గాతవిదో గాతవిదో గాతుం విద్వా విద్వా గాతుం గాతవిదో గాతవిదో గాతుం విద్వా గాతవిద ఇతి గాతో విదః గాతుం విద్వా విద్వా గాతుం గాతుం విద్వా గాతుం గాతుం విద్వా గాతుం గాతుం విద్వా గాతుం విద్వా గాతుం గాతుం విద్వా విద్వా గాతుమిదేత గాతుం విద్వా విద్వా గాతుమిద గాతుమిదేత గాతుం గాతుమిత మనసో మనస ఇత గాతుం గాతుమిత మనసః ఇత మనసో మనస ఇతేత మనసస్పతే పతే మనస ఇతేత మనసస్పతే మనసస్పతే పతే మనసో మనసస్పద ఇమమిమం పతే మనసో మనసస్పద ఇమం పద ఇమమిమం పతే పద ఇమన్నో న ఇమం పతే పద ఇమన్నః ఇమన్నో న ఇమమిమన్నో దేవదేవ న ఇమమిమన్నో దేవ నో దేవదేవ నో నో దేవదేవేషు దేవేషు దేవ నో నో దేవదేవేషు దేవదేవేషు దేవేషు దేవదేవదేవేషు యజ్ఞం యజ్ఞం దేవేషు దేవదేవదేవేషు యజ్ఞం దేవేషు యజ్ఞం యజ్ఞం దేవేషు దేవేషు యజ్ఞ స్వాహా స్వాహా యజ్ఞం దేవేషు దేవేషు యజ్ఞ స్వాహా యజ్ఞ స్వాహా స్వాహా యజ్ఞం యజ్ఞ స్వాహా వాచి వాచి స్వాహా యజ్ఞం యజ్ఞ స్వాహా వాచి స్వాహా వాచి వాచి స్వాహా స్వాహా వాచి స్వాహా స్వాహా వాచి స్వాహా స్వాహా వాచి స్వాహా వాచి స్వాహా స్వాహా వాచి వాచి స్వాహా వాతే వాతే స్వాహా వాచి వాచి స్వాహా వాతే స్వాహా వాతే వాతే స్వాహా స్వాహా వాతే ధా ధా వాతే స్వాహా స్వాహా వాతే ధా వాతే ధా ధా వాతే వాతే ధా భా ఇతి ధా శ్రియమేవావరుంధే శ్రీదేవాదే పునర్నివేద్యాః క్షేమో వై రాష్ట్రస్య శీతోమశస్యతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి రోచమానశోభనः శోభమానः కళ్యాణः ధాన్యం ధనం వశం బహుపుత్రలాభం శతసంవత్సరం దీర్ఘమాయుః. సిద్ధేశ్వర స్వామి దేవత పరిపూర్ణ అనుగ్రహ ప్రసాద సిద్ధిరస్తు. నిరంతరం ధర్మ కార్య ధర్మాచరణ యోగ్యతా సిద్ధిరస్తు. సర్వేషాం భక్తజనానాం ఆయుష్యాభివృద్ధిరస్తు. देवराज सेव्यमान पावनाग्रिपङ्कजं ज्ञालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे. भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे. शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयम्
भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे मुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन् मनोज्ञ हेम किङ्किणीलसत्कटिं काशिकापुरा